जय श्री कृष्ण. यात आहे. जय श्री कृष्ण दादा. जय श्री कृष्ण. ओम नमस्ते गणपते. त्वमेव प्रत्यक्ष तत्वमसि. त्वमेव केवल कर्तासि. त्वमेव केवल धर्तासि. त्वमेव केवलं हर्तासि. त्वमेव सर्व खलिदं ब्रह्मासि. त्वं साक्षात्मासि नित्यं. वृत्तं वच्मि सत्यं वच्मि. अवत्वं माम अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानवं शिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरार्धात् अवदक्षिणार्धात् अवचोधार्धात् अवधरार्धात् सर्वतो मा पाहि पाहि समन्तात्. त्वं वाङ्मये त्वं चिन्मये त्वम् आनन्दमये त्वं ब्रह्मामये त्वं सच्चिदानन्द द्वितीयोऽसि. त्वं प्रत्यक्षं ब्रह्मासि. त्वं ज्ञानमयो विज्ञानमयोऽसि. सर्वजगदिदं तत्त्वजायते सर्वजगदिदं तत्त्वष्ठिष्ठति. सर्वजगदिदं त्वयि लयमेष्यति. सर्वजगदिदं त्वयि प्रत्ययति. त्वं भूमिरापो निलो नभः. त्वं चात्वारि वाक्प्रधाने त्वं गुणत्रयातीत त्वं देहत्रयातीत त्वं कालत्रयातीत त्वं मूलाधारस्थितोऽसि नित्यं. त्वं शक्तित्रयात्मकं. त्वं योगिनो ध्यायन्ति नित्यं. त्वं ब्रह्मा त्वं विष्णुस्तं त्वं रुद्रस्तं त्वं अग्निस्तं इंद्रस्तं त्वं अग्निस्तं त्वं वायुस्तं त्वं सूर्यमास्तं त्वं चंद्रमास्तं त्वं ब्रह्मा भूर्भुवस्वरोपम् गणादि पूर्वमूर्छादं वर्णादि तदनन्तरम् अनुस्वारं परन्तरः अर्धेन्दुलुसितं तारेण रुत्तम् एतत्त्वमनुस्वरूपं. गकार पूर्वरूपम् अकारो मध्यम रूपम् अनुस्वार पश्चात रूपम् बिन्दुरूपं नादसन्धानं संहिता संधि तैषा गणेश विद्या गणकृषिः निश्चित गायत्री छन्दः गणपति देवता. ओम गण गणपते नमः. एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्. एकदन्तं चतुर्हस्तं पाशमूषमङ्कुशधारिणं रदचवरदं हस्तिबृंहाणं मूषकध्वजं रक्तलम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्ग रक्तपुष्पे सुपूजितं भक्तानुकम्पिं देव जगत्कारकम् अच्युतम् अविर्भूतो च सृष्टोदो प्रकृते पुरुषात् परम् एवं ध्यायन्ति यो नित्यं स योगी योगिन वरः. नमो व्रातपतये नमो गणपतये नमो प्रथमपतये नमस्तुते लंबोदरा एकदंताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः. विनोद आहे महाजन. जय श्री कृष्ण दादा. जय श्री कृष्ण ताई. ओम नमस्ते गणपतये. त्वमेव प्रत्यक्षं तत्त्वमसि. त्वमेव केवलं कर्तासि. त्वमेव केवलं धर्तासि. त्वमेव केवलं हर्तासि. त्वमेव सर्वं खल्विदं ब्रह्मासि. त्वं साक्षादात्मासि नित्यं. ऋतं वच्मि सत्यं वच्मि. त्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवधरात्तात् सर्वतो मां पाहि पाहि समन्तात्. त्वं वाङ्मय स्वं चिन्मयः त्वम् आनन्द स्वयं ब्रह्ममयः त्वं सच्चिदानन्दादित्योऽसि. त्वं प्रत्यक्षं ब्रह्मासि. त्वं ज्ञानमयो विज्ञानमयोऽसि. सर्वे जगदन् त्वत्तो जायते सर्वे जगदिदं त्वत्तस्तिष्ठति. सर्वे जगदिदं त्वयि लयमेष्यति. सर्वे जगदिदं त्वयि प्रत्येति. त्वं भूमिरापो नलो नीलो नभः. त्वयि चत्वारि वाक्पदानि. त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं. त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं. त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरोम्. गणादिं पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वार परतरः अर्धेन्दुलसितं तारेण वृद्धम् एतत्तव मनुस्वरूपम्. गकार पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार शान्त्यरूपम् बिन्दुरुत्तररूपम् नादसन्धानं संहिता संधिः सैषा गणेश विद्या गणकऋषिः निश्चित गायत्री छन्दः गणपतिर्देवता. ओम गं गणपतये नमः.
एकदन्ताय विद्महे वक्रतुंडाय धीमहि तन्नो दन्ति प्रचोदयात्। एकदन्तै चतुर्हस्तं पाशमङ्कुशधारिणं हृदयं च वर्धं हस्तै बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पै सुपूजितं भक्तानुकम्पिनै देवै जगत्कारणमच्युतम् आविर्भूतै च सृष्ट्यादौ प्रकृते पुरुषात् परम् एवं ध्यायतो नित्यं स योगी योगिनां वरः। नमो रातपते नमो गणपते नम प्रमथपते नमस्तेस्तु लंबोदराय एकदंताय विघ्ननाशिने शिवसूताय श्री वरदमूर्ते नमो नमः। जय श्री कृष्ण दादा। जय श्री कृष्ण ताई। हेमलता दीदी। हाँ, जय श्री कृष्ण भाई। जय श्री कृष्ण। ओम गणेशाय नमः। ओम नमस्ते गणपते तुमेव प्रत्यक्ष तत्त्वसि तुमेव केवलं कर्तासि तुमेव केवलं धर्तासि तुमेव केवलं हर्तासि तुमेव सर्वं खल्दिवं ब्रह्मासि त्वं साक्षादंसि नित्यं ऋतुं वच्मि सत्यं वच्मि अब त्वं मा अब भक्तारम् अब सोतारम् अब दातारम् अब धातारम् अवानुष्यं शिष्यम् अब पश्चातात अब पुरुषातात अब उत्तरातात अब दक्षिणातात अब चौधरातात अब धारातात सर्वतं मा पाहि पाहि समान्तात तं वायुमश्च चिन्मयः तं आनन्दमयः त्वं ब्रह्ममयः त्वं सच्चिदानन्द द्वितीयसि त्वं प्रत्यक्ष ब्रह्मसि त्वं ज्ञानमय विज्ञानमयसि सर्वं जगदितं तत्त्वं जायते सर्वं जगदितं तत्त्वं स्थितति सर्वं जगदितं ताय लयमेष्यति सर्वं जगदितं ताय प्रत्ययति त्वं भूमिरोप नलो नीलो नवः तं चात्वारि भक्पदानि त्वं गुणत्रतातीतः त्वं अवस्थातातीतः त्वं देहतातीतः त्वं कालत्रातीतः त्वं मूलाधारस्थितं स्थितंसि नित्यं त्वं शक्तित्रातकः त्वं योगिनं ध्यायति नित्यं त्वं ब्रह्मास्तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्म भूर्भुवस्वरूपं स्वरूपं गणादि पूर्वं उच्चं वन्नादि तदन्तरम् अनुस्मारं परतरः अर्धं दुलसितं तारणं रुद्धं एतं मनुष्यरूपं गकार पूर्वरूपम् अकार मध्यमरूपम् अनुस्मारश्चन्त्यरूपं बिन्दुत्रातरूपं नानादिसन्धानं सहितं सन्धि शेषाय गणस विद्याय गणकऋषिः निच्छुन्द गायत्री छन्दः गणपतिर्देवता ओं गं गणपते नमः। एकदन्ताय विद्महि वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कोशधारिणं रुदं च वरदं हस्ते बिभ्राणं मुषकध्वजं रक्तं लम्बोदरं सुपकर्णं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पेषु पूजितं भक्तानुकम्पिनं देव जगत्कारणं मुच्यतम्। अभिभूतं च सृष्टं प्रकृते पुरुषात् परम् एवं ध्यायति यं नित्यं स योगी योगिनं वरः। नमः व्रतप्रताय नमः गणपते नमः प्रथमप्रते नमस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्ते नमो नमः। पुष्पलता दीदी पाणीग्राही। जय श्री कृष्ण भैया। जय श्री कृष्ण दीदी। ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मसि नित्यं
ऋतुं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानम शिष्यम् अवपश्चातात् अवपुरुषोत्तात् अवोत्तरात् अवदक्षिणातात् अवचोर्धात् तात अवोद्धारात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वं आनन्दमयस्त्वं ब्रह्ममय त्वं सच्चिदानन्द द्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमय विज्ञानमयोऽसि सर्वं जगदिदं त्वयो जायते सर्वं जगदिदं तत्तोऽस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चात्वारि वाक्यप्रदानि त्वं गुणात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधार स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनं ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरम् गणादिं पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्रम् एततव मनुष्यरूपम् गकारः पूर्वरूपम् अकारमध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरूपम् नादं संधानं संहिता संधिः सैषा गणेश विद्या गणकऋषिः निच्छुत गायत्री छन्दः गणपति देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमकुशधारिणं रदं च वरदं हस्तौ बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूपकर्णकं रक्तवाससं रक्तानगन्धनुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं दैवं जगत्कारणं मुच्यतम् आविर्भूतं च सृष्ट्याद् प्रकृतः पुरुषोत्परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमः व्रातपते नमः गणपतये नमः प्रमथपतये नमस्तेस्तु लंबोदराय एकदन्ताय विघ्ननाशिनो शिवसुताय श्रीवरदमूर्तये नमो नमः प्रियांकते रश्मिते अर्पणते मोडके ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि
त्वमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानम् अवशिष्यम् अवपश्चातात् अवपुरस्तात् अव उत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाधरातात् अर्वतो मां पाहि पाहि समन्तात् तं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममय त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयोऽपि ज्ञानमयोऽसि सर्वं जगदिदं तवत्तो जायते सर्वं जगदिदं तत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं तं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरो गणादिं पूर्वमूर्छाय वर्णादिं तदनन्तर अनुस्वरा कर्तरा अर्धेन्दूलसितं तारेण रिक्तम् एतत्त्वमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यम रूपम् अनुस्वार शान्त्यरूपं बिन्दुरुक्तरूपं नादः सन्दानां संहिता सन्धिः शेषा गणेश विद्या गणकृषि निश्रुत गायत्री छंद गणपतिर्देवता ओम गणगणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशङ्कुशधारिणं हृदयं च वरदं हस्तैरभिभ्राणं मुषध्वजं रतं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गणरक्तपुष्पे सुपूजितं भक्तानुकम्पीन देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः उषाताई गुडे. उषाताई आपण हँड रेस केला होता. हा अनम्यूट केलं नव्हतं. बर घ्या ताई. हो हो. जय श्रीकृष्ण दादा. जय श्री कृष्ण ताई. हरि ओम. ओम नमस्ते गणपतये त्वमेव प्रत्यक्ष तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वं खल्विदं ब्रह्मासि तं साक्षादात्मासि नित्यं वृत्तं वच्मि सत्यं वच्मि अवतं वाम अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचान अवशिष्यम् अवं पश्चातात् अवपुरस्तात् अवतरोतात् अवदक्षिणातात् अवचोर्धातात् अवधरातात् सर्वता मा पाहि पाहि समन्तात् तं वाङ्मयस्य चिन्मयः त्वां नित्यमयस्य ब्रह्ममया तं सच्चिदानन्दद्वितीयोऽसि तं प्रत्यक्ष ब्रह्मासि तं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वजायते सर्वं जगदिदं तत्त्वतिष्ठति सर्वं जगदिदं तये लयमेष्यति सर्वं जगदिदं तये प्रत्येति तं भूमिरापो नलो नीलो नभः तं चत्वारि वाक्यपदानि तम गुणत्रया त्रयातीतः तं देहत्रयातीतः तं कालत्रयातीतः तं मूलाधारस्थितोऽसि नित्यं तं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं तं ब्रह्मा तं विष्णु तं रुद्र तं इन्द्रस्तव अग्निस्तव वायुस्तव सूर्यस्तव चन्द्रमास्तव ब्रह्म भूर्भुवस्वरं घनादि पूर्वमूर्छाय वर्णादि तदन्तरम् अनुस्वार परतरम् अर्धेन्दुर्सीतं तारेरुद्धम् एततवमनुस्वरूपं गकारो पूर्वरूपम् अकारो मध्यम रूपम् अनुस्वार शान्तरूपं बिन्दुरूतरूपम्
नादसन्धानं संहिता सन्धिः शैषा गणेश विद्या गणकऋषि निष्ठुर्गायत्री छन्दः गणपतिर्देवताः ॐ गणपते नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशाङ्कुशं धारिणं मृदं च वरदं च हस्तबिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवासासं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणम् अच्युतम् अविर्भूतसृष्ट्यादौ प्रकृते पुरुषात् परम एवं ध्यायन्ति यो नित्यस् योगी योगिनावरः। नमो व्रातपतये नमो गणपतये नमो प्रथमपतये नमस्ते नमस्तेस्तु लंबोदर एकदंताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। स्नेहलताई कुलकर्णी. ताई आपण म्हणणार आहात का? हँड रेस केला होता. हो हो नमस्कार. जय श्री कृष्ण. गणपती बाप्पा मोरया. गणपती बाप्पा. घ्या ताई. श्री गणेशाय नमः. ओम नमस्ते गणपतये. त्वमेव प्रत्यक्षं तत्त्वमसि. त्वमेव केवलं कर्तासि. त्वमेव केवलं धर्तासि. त्वमेव केवलं हर्तासि. त्वमेव सर्वं खलु इदं ब्रह्मासि. त्वं साक्षात् आत्मासि नित्यम्. ऋतं वच्मि ऋतं वच्मि सत्यं वच्मि. अवत्वं माम् अववक्तारम्. अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानम् अवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अव उत्तरातात् अवदक्षिणातात् अवच ऊर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात्. त्वं वाङ्मयः त्वं चिन्मयः त्वम् आनन्दमयः त्वं ब्रह्ममयः त्वं सच्चिदानन्दद्वितीयोऽसि. त्वं प्रत्यक्षं ब्रह्मासि. त्वं ज्ञानमयो विज्ञानमयोऽसि. सर्वं जगदिदं त्वत्तो जायते. सर्वं जगदिदं त्वत्तः तिष्ठति. सर्वं जगदिदं त्वयि लयमेष्यति. सर्वं जगदिदं त्वयि प्रत्येति. त्वं भूमिरापो अनलो अनिलो नभः. त्वं चत्वारि वाक्पदानि. त्वं गुणत्रयातीतः. त्वं गुणत्रयातीतः. त्वं देहत्रयातीतः. त्वं कालत्रयातीतः. त्वं मूलाधारस्थितोऽसि नित्यं. त्वं शक्तित्रयात्मकः. त्वां योगिनो ध्यायन्ति नित्यं. त्वं ब्रह्मः त्वं विष्णुः त्वं रुद्रः त्वम् इन्द्रः त्वम् अग्निः त्वं वायुः त्वं सूर्यः त्वं चन्द्रमाः त्वं ब्रह्मभूर्वस्वरो. गणादिं पूर्वमुच्चार्यम् वर्णादिं तदनन्तरम्. गणादिं पूर्व उच्चार्यं वर्णादिं तदनन्तरम्. अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम्. एतत्तव मनुस्वरूपं. गकारः पूर्वरूपम्. अकारो मध्यमरूपम्. अनुस्वारः चान्त्यरूपम्. बिन्दुः उत्तररूपम्. नादः सन्धानं संहिता सन्धिः. स एषा गणेश विद्या गणकऋषिः. निःसृत गायत्री छन्दः. गणपतिर्देवता. ॐ गं गणपते नमः.
एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्ते अस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्ते नमो नमः। जिजाबाई ताई पाटील. जय श्री कृष्ण दादा. जय श्री कृष्ण ताई. ओम नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं करतासि तमेव केवलं धर्तासि तमेव केवलं हरतासि तमेव सर्वं खलविदं ब्रह्मासि त्वां साक्षादात्मासि नित्यं वृत्तवच्चिं सत्यवच्विम् अवत्वामम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुच्चानमवं शिष्यम् अवपश्चातात अवपुरस्तात अवउत्तरातात अवदक्षिणातात अवचोर्धातात अवाधरातात सर्वतो मां पाहि पाहि समान्तात् त्वं वाग्मयस्तिन्मयः त्वामानन्दमयस्तो ब्रह्ममयः त्वं सच्चिदानन्दो द्वितीयोऽसि त्वं प्रत्यक्ष ब्रह्मासि त्वज्ञानमयो विज्ञानमयोऽसि सर्वं जगदितं तत्त्वो जायते सर्वं जगदितं तत्त्वतिष्ठति सर्वं जगदितं त्वयि लयमेष्यति सर्वं जगदितं त्वयि प्रत्येति त्वां भूमिरापो नलो निलो नभः तं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मस्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यास्त्वं चन्द्रमास्त्वं ब्रह्म पूर्वोऽसरोम् गणादिपूर्वमुच्चार्यं वर्णादि तदनन्तरम् अनुस्वार परतरः अर्धे दूलसितं तार्यन्यरुद्वम् एतत्त्वं मनुष्यरूपम् गकार पूर्वरूपम् अकारो मध्यम रूपम् अनुस्वार चान्तरूपम् बिन्दुतरूपम् नानं संधानं सहिता संधिः शेषा गणेश विद्या गणकऋषिः नृत्यद् गायत्री छन्दः गणपति देवता ओम गण गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशं कुशं च धारिणं रजतवर्धं हस्तिभ्रान्नं मुषकध्वजं रक्तलम्बोदरशूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्तं रक्तपुष्पे सुपूजितं भक्तानुकम्पिं देवं जगत्कार्यमुच्यतम् अविर्भूत्यार्चे सृष्ट्यार्जो प्रकृते पुरुषोत्परमम् एव ध्यायान्ति यो नित्यस योगी योगिनावरः। नमो व्रतपतये नमो गणपतये नमः प्रथमपतये नमस्ते तु लंबोदराय एकदन्ताय विघ्ननाशेने शिवसूताय श्रीवरदमूर्तये नमो नमः। जय श्री कृष्ण दादा. जय श्री कृष्ण दीदी. ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि
त्वं साक्षात् आत्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानम् अवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वै जगदिदं त्वत्तो जायते सर्वै जगदिदं त्वत्तस्तिष्ठति सर्वै जगदिदं त्वयि लयमेष्यति सर्वै जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वयि चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वयि योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरम् गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्थिं तुलसितं तारेण रुद्धम् एतत्तवमनुस्वरूपं गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादसन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निःसृत गायत्री छन्दः गणपते देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं हृदये च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तलम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवै जगत्कारणमच्युतम् आदिर्भूतै च सृष्ट्यादौ प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो प्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः एतदथर्वशीर्षं योधीते स ब्रह्म भूयाय कल्पते स सर्वतः सुखमीधते स सर्वविघ्नैर्न बाध्यते स पञ्चमहापापात् प्रमुच्यते सायमधीयानो दिवसकृतं पापन्नाशयति प्रातरधीयानो रात्रिकृतं पापन्नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति सर्वत्राधीयानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति इदमथर्वशीर्षमशिष्याय न देयं यो यदि मोहाधास्यति स पापीयान् भवति स यशोवान् भवति यो सहस्रावर्तनात् यं काममधीते तन्तमनेन साधयेत् अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामनश्नं जपति स विद्यावान् भवति स यशोवान् भवति इत्यर्थवर्णवाक्यं ब्रह्माद्यवर्णं विद्यात् न बिभेति कदाचनेति यो दुर्वाङ्कुरैर्यजति स वै श्रवणपमो भवति यो लार्जैर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यस्साज्य समिद्भिर्यजति स सर्वं लभते अष्टौ ब्राह्मणान् सम्यक् ग्राहयित्वा
सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमां सन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते ससर्वविद् भवति य एवं वेद इत्युपनिषत्। ॐ सहना भवतु सहनो भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवांसस्तनूभिः यशेमदेवहितं यदायुः। ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्वविदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। इति श्रीगणपत्यर्थवशेषसमाप्तम्। जय श्री कृष्ण दादा।